पथसूर्यमूलमन्त्रस्तोत्रम् भैरव उवाच अधुना देवि वक्ष्यामि स्तोत्रं मन्त्रनिरूपणम् पञ्चमाङ्गमयं तत्त्वं सर्वापत्तारणं ध्रुवम् अष्टसिद्धिमयं साध्यं सिद्धिदं बुद्धिवर्धनं सर्वामयप्रशमनम् तेजोबलविवर्धनम् महदारिद्र्यहरणम् पुत्रपौत्रप्रदं पुत्र शिवे भोगापवर्गदं लोके रहस्यं मम पार्वती विनियोगः स्तोत्रस्यास्य महादेवी ऋषिर्ब्रह्मा समीरितः गायत्र्यं छन्द इत्युक्तम् देवता सविता स्मृतः बीजं च ब्योशमाख्यातम मायाशक्तिरितीरिता प्रणव कीलकं देवी विश्वं दिग्वंदनं ततः भोगापवर्गसिध्यर्थं विनियोग प्रकीर्तितः अस्य श्री सूर्यस्त्र मंत्री ब्रह्मषि गायत्री छंद सविता देवता हरा बीज ह्री शक्ति ओं कीलक नमो दिग्वधन पाठे सिद्ध्यनियोग ध्यान देदीप्यमन मुकुटम मणिकुण्डलमण्डितम् विस्फुरालिङ्गितं ध्यात्वा स्तोत्रमेतदुदीरयेत् कल्पान्तानलकोटिभास्वरमुखं सिन्दूरधूलीजपा वर्णं रत्नकिरीटिनं द्विनयनं श्वेताब्जमध्यासनम् नानाभूषणभूषितम् स्मितमुखम् रक्ताम्बरम् चिन्मयम् सूर्यम् स्वर्णसरोजरत्नकलशौ दोर्भ्याम् दधानम् भजे स्तोत्रम् वेदाद्यम् नादबिन्दुस्फुरितशिकलालङ्कृतम् मंत्रमूलम् यो ध्यायेद् वेद विद्याध्ययन विरहितो जाड्यपूर्णो दरिद्रः सद्यः स क्षोणीपालो ज्वल मुकुटलसद् रत्न नीराजिताङ्घ्रिर् बागीशं जेष्यते द्राक् सुरसदसि सुधा पूरिताभिश्च वाग्भिः शिवाकारं वह्निम् शशधरकलाबिन्दुललितम् विभो ध्यायेच्चित्ते मनुमुकुटरत्नम् जपति यः ससङ्ग्रामे जित्वा सकलरिपुसङ्घातमचिरात् भवेत्सम्राद्भूमौ व्रजति हि पराशुस्तवपदम् व्योमानलारूढमिति स्मरेद्यो वामाक्षिबिन्द्वीन्दुकलाभिरामम् गद्यादिपद्यामृतवर्षिणी वाक् वक्त्रे विभूतस्य करस्थिता श्रीः शक्तिम् भक्तियुतो जपेद्यदि मनोर्मध्ये स्मरन् भास्करम् रोगार्दो निजशक्तिकामरसि हाला वीरो वीर्यमयो निरामय बपुर्भूत्वेह भुक्त्वा श्रियम् स्वर्गस्त्रीजनबीजितः स भगवन् धामाव्ययं यास्यति सूर्यायेत्यभिदाक्षराणि जपते यो देव सूर्योदये मूकः शोकयुतो महामयमयो दारिद्र्यपीडाकुलः सद्यो गद्यसुपद्यसारसरला निर्याति वाणीमुखात् तस्यारोग्यतनोर्भवन्ति भगवन् वश्याः सदा सम्पदः विश्वम् विश्वमनोर्विभोञ्चलगतम् यो मानसे सञ्जपेत् रात्रौ कामकलासमाहिततनुः कामातुरः कौतुकी कामम् हन्ततिलोत्तमोत्तमतमा कामाभिरामासमा सद्यस्तस्य भविष्यति महा तेजस्विनो मानिनः मणिमुगुटमरीचिः स्फीतभास्वल्ललाटम् कनककलशदिव्याम्भोजहस्तारबिन्दम् निखिलनिगमगम्यं विस्फुरालिङ्गिताङ्गम् मनसि सरसि ज्येष्ठम् सूर्यमीशं नमामि भूगे हशोभितसुरारणभूषिताष्ट पत्राञ्चितात्मवसुकोणसुराश्रविन्दौ देवं निषण्णमुदिताषु सहस्रभाश्वत। देहं भजामि भगवन्तमनन्तमाद्यम् इति स्तोत्रम् मन्त्रात्मकमखिलतन्त्रोद्धृतमिदम् पठेत् प्रातः स्नादो मिहिरभुवनेशस्य भवतः भवेद्भोगी भूमौ विभवसहितः कीर्तिसहितः परत्रान्ते विष्णोर् ब्रजति परमं धामसवितुः इतिरं देवि पञ्चाङ्गम् देवदेवस्य भास्वतः हा। तव स्नेहान्मयाख्यातं नाख्येयं यस्य कस्यचित् यद्गृहे वर्तते पुण्यम् पञ्चाङ्गम् परमात्मनः सबीतु सर्व सर्वस्वं रहस्यं गुह्यं उत्तमं निश्चला लक्ष्मीर् दासीव बसतिं चरेत् नागनिर्भीतिर् न ना दारिद्र्यं नारोगो नाप्यु पद्रवः नराज ना भीतिर् नो शोकः सदा सर्वार्थसम्पदः इदं तत्त्वं हि तत्त्वानां रहस्यं देवदुर्लभम् अदातव्यमभक्ताय दातव्यं च महात्मने गुह्यातिगुह्यगुह्यञ्च सूर्यपञ्चाङ्गमुत्तमम् सर्वदा सर्वथा गोप्यम् गोपनीयं स्वयोनिवत् इति श्रीरुद्रयामले तन्त्रे श्रीदेवीरहस्ये सूर्यमूलमन्त्रस्तोत्रं नाम पञ्चत्रिंशः पटलः